शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये आपतापमहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् हार्तानामार्तिहन्तारं पीतानां भीतिनाशनं द्विषतां कालदण्डन्तं रामचन्द्रं नमाम्यहम् मनोज्जवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं सरसा नमामि कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं चरितं रघुनाथस्य शतकोटिप्रविस्थिरम् एकैकमक्षरं पुंसां महापातकनाशनम् इति रामायणे आदिकाव्ये सुन्दरकाण्डे एकोचत्वारिंशः सर्गः। Now it is 51 India. Huh? 41. What? 41. Okay. चतुर्थैः विद्यते न सामरक्षस्सु गुणाय कल्पते न दानमर्थोपचितेषु युज्यते न भेदसाध्या बलदर्पिता जनाः पराक्रमस्त्वेव ममेह रोचते न चास्य कार्यस्य पराक्रमादृते विनिश्चयः कश्चिदिहोपपद्यते हतप्रवीरा हिरणे हि राक्षसाः कथञ्चिदीयुर्यदिहाद्यमार्दवम् कार्ये कर्मणि निर्दिष्टे यो बहून्यपि साधयेत् पूर्वकार्याविरोधेन स कार्यं कर्तुमर्हति न केकः साधको हेतुः स्वल्पस्यापीह कर्मणः यो ह्यर्थं बहुधा वेद स समर्थोऽर्थसाधने इहैव तावत् कृतनिश्चयो ह्यहं यदि व्रजेयं प्लवगेश्वरालयम् परात्मसम्मर्दविशेषतत्त्ववित्ततः कृतं स्यान्मम भर्तृशासनम् कथं नु खल्वद्य भवेत् सुखागतं प्रसख्य युद्धं मम राक्षसैः सह तथैव खल्वात्मबलं च सारवत् सम्मानयेन्मां च रणे दशाननः ततः समासाद्य रणे दशाननं समन्त्रिवर्गं सबलप्रयायिनम् हृदि स्थितं तस्य मतं बलं च वै सुखेन मत्वाहमितः पुनर्व्रजे इदमस्य नृशंसस्य नन्दनोपममुत्तमं वनं नेत्रमनः कान्तं नानाद्रुमलतायुतम् इदं विध्वंसयिष्यामि शुष्कं वनमिवानलः अस्मिन् भग्ने ततः कोपं करिष्यति दशाननः ततो महत्साश्वमहारथद्विपं बलं समादेक्ष्यति राक्षसाधिपः त्रिशूलकालायसपट्टिसायुधं ततो महद्युद्धमिदं भविष्यति अहं तु तैः संयति चण्डविक्रमैः समेत्य रक्षोभिरसख्य विक्रमः निहत्य तद्रावणचोदितं बलं सुखं गमिष्यामि कपीश्वरालयम् ततो मारुतवत्क्रुद्धो मारुतिर्भीमविक्रमः ऊर्वेगेन महता द्रुमान् क्षेप्तुमथारभत ततस्तु हनुमान् वीरो बभञ्जप्रमदावनं मत्तद्विजसमाघुष्टं नानाद्रुमलतायुतं तद्वनं मथितैर्वृक्षैर्भिन्नैश्च सलिलाशैः चूर्णितैः पर्वताग्रैश्च बहुवा प्रियदर्शनम् नानाशकुन्तविरुतैः प्रभिन्नैः सलिलाशयैः ताम्रैः किसलयैः क्लान्तैः क्लान्तद्रुमलतायुतम् न बभौ तद्वनं तत्र दावानलहतं यथा व्याकुलावर्णारेजुर्विह्वला इव तालताः लतागृहैश्चित्रगृहैश्च नासितैर्महोरगैर्व्याळमृगैश्च निर्धुतैः शिलागृहैरुन्मथितैस्तथा गृहैः प्रणष्टरूपं तदभून्महद्वनम् सा विह्वला शोकलता प्रताना वनस्थली शोकलता प्रताना जाता दशास्य प्रमदावनस्य कपेर्बलाद्धिप्रमदावनस्य सतस्य कृत्वार्थपतेर्महाकपिर्महद्जडीकं मनसो महात्मनः युयुत्सुरेको बहुभिर्महाबलैः श्रियाज्वलं तोरणमास्थितः कपिः
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 41 सर्गः। अथ 42 सर्गः। ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूवुस्त्राससम्भ्रान्ताः सर्वे लङ्कानिवासिनः। विद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणः रक्षसाञ्च निमित्तानि क्रूराणि प्रतिपेदिरे। ततो गतायां निद्रायां राक्षस्यो विकृताननाः तद्वनं ददृशुर्भग्रं तञ्च वीरं महाकपिम्। सता दृष्ट्वा महाबाहुर्महासत्त्वो महाबलः चकार सुमहद्रूपं राक्षसीनां भयावहम्। ततस्तं गिरिसङ्काशमतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा पप्रच्छुज्जनकात्मजाम्। कोऽयं कस्य कुतो वायं किन्निमित्तमिहागतः कथं त्वया सहानेन संवादः कृत इत्युत। आचक्ष्वनो विशालाक्षिमाभूत्ते सुभगे भयं संवादमसितापाङ्गे त्वया किं कृतवानयम्। अथाब्रवीन्महासाध्वी सीता सर्वाङ्गसुन्दरी रक्षसां भीमरूपाणां विज्ञाने मम का गतिः। यूयमेवाभिजानीत योऽयं यद्वा करिष्यति अहिरेव ह्यहेः पादान् विजानाति न संशयः। अहमप्यस्य भीतास्मि नैनं जानामि कोऽन्वयं वेद्मि राक्षसमेवैनं कामरूपिणमागतम्। वैदेह्या वचनं श्रुत्वा राक्षस्यो विद्रुता दिशः स्थिताः काश्चिद्गताः काश्चिद् रावणान् निवेदितुम्। रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीममाख्यातुमुपचक्रमुः। अशोकवनिका मध्ये राजन् भीमवपुः कपिः सीतया कृतसंवादस्तिष्ठत्यमितविक्रमः। न च तं जानकी सीता हरिं हरिणलोचना अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति। वासवस्य भवेद्दूतो दूतो वैश्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया। तेन त्वद्भुतरूपेण यत्तत्तव मनोहरं नानामृगगणाकीर्णं प्रमृष्टं प्रमदावनम्। न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः यत्र सा जानकी सीता सतेन न विनाशितः। जानकी रक्षणार्थं वा श्रमाद्वा नोपलभ्यते अथवा कश्रमस्तस्य सैव तेनाभिरक्षिता। चारुपल्लवपुष्पाढ्यं यं सीता स्वयमास्थिता प्रवृद्धस्य शुपावृक्षः स च तेनाभिरक्षितः। तस्योग्ररूपस्योग्रत्वं दण्डमाज्ञातुमर्हसि सीता सम्भाषिता येन तद्वनं च विनाशितं। मनः परिगृहीतां तां तव रक्षो गणेश्वर कस्सीतामभिभाषेत यो न स्याच्चक्तजीवितः। राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः हुताग्निरिव जज्वालकोपसंवर्तिते क्षणः। तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन्नास्रबिन्दवः दीप्ताभ्यामिव दीपाभ्यां सार्चिषस्नेहबिन्दवः। आत्मनः सदृशान् शूरान् किङ्करान् नाम राक्षसान् व्याधिदेशमहातेजा निग्रहार्थं हनूमतः। तेषामशीतिसाहस्रं किङ्कराणां तरस्विनां निर्ययुर्भवनात् तस्मात् कूटमुद्गरपाणयः। महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनुमद्ग्रहणोद्यताः। ते कपीन्द्रं समासाद्य तोरणस्थमवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकम्। ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः आजघ्नुर्वानरश्रेष्ठं शरैरादित्यसन्निभैः मुद्गरैः पट्टिसैः शूलैः प्रासतोमरशक्तिभिः
परिवार्य हनुमन्तं सहसा तस्थुरग्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षितावाविध्यलाङ्गूलं ननारजमहास्वनं स भूत्वा सुमहाकायो हनुमान् मारुतात्मजः धृष्टमास्फोटयामास लङ्कां शब्देन पूरयन् तस्यास्फोटितशब्देन महता सानुनादिना पेतुर्विहङ्गा गगनादुच्चैश्चेदमघोषयत् जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां तस्य सन्नादशब्देन ते भवन् भयशङ्किताः ददृशुश्च हनूमन्तं सन्ध्यामेघमिवोन्नतम् स्वामि सन्देशनिश्शङ्कास्ततस्ते राक्षसाः कविं चित्रैः प्रहरणैर्भीमैरभिपेतुस्ततस्ततः सतैः परिवृतः शूरैः सर्वतः स महाबलः आससादाय सम्भीमं परिघं तोरणाश्रितं सतं परिघमादाय जघानरजनीचरान् सपन्नगमिवादाय स्फुरन्तं विनतासुतः विचचाराम्बरे वीरः परिगृह्य च मारुतिः सहत्वा राक्षसान् वीरान् किङ्करान् मारुतात्मजः युद्धकाङ्क्षी पुनर्वीरस्तोरणं समुपाश्रितः कुतस्तस्मात् भयान्मुक्ताः कतिचित् तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन् स राक्षसानां निहतं महद्बलं निशम्य राजा परिवृत्तलोचनः समारिदेशाप्रतिमं पराक्रमे प्रहस्तपुत्रं समरे सुदुर्जयम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 42 सर्गः। अथ 43 सर्गः। अथ 43 सर्गः। ततः स किङ्करान् हत्वा हनुमान् ध्यानमास्थितः वनं भग्नं मया चैत्यप्रासादो न विनाशितः तस्मात् प्रासादमप्येनं भीमं विध्वंसयाम्यहम् इति सञ्चिन्त्य मनसा हनुमान् दर्शयन् बलं चैत्यप्रासादमाप्लुत्य मेरुशृङ्गमिवोन्नतम् आरुरोह कपिश्रेष्ठो हनुमान् मारुतात्मजः आरुह्य गिरिसङ्काशं प्रासादं हरियूथपः बभौ स सुमहातेजाः प्रतिसूर्यैवोदितः सम्प्रधृष्य च दुर्धर्षं चैत्यप्रासादमुत्तमम् हनुमान् प्रज्वलन् लक्ष्म्या पारियात्रोपमोऽभवत् स भूत्वा सुमहाकायः प्रभावान् मारुतात्मजः धृष्टमास्फोटयामास लङ्कां शब्देन पूरयन् तस्यास्फोटितशब्देन महता श्रोत्रघातिना पेतुर्विहङ्गमास्तत्र चैत्यपालाश्च मोहिताः अस्त्रविज्जयतां रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि विशतां सर्वरक्षसाम् एवमुक्त्वा विमानस्थश्चैत्यस्थान् हरियूथपः ननाद भीमनिर्ह्रादो रक्षसां जनयन् भयम् तेन शब्देन महता चैत्यपालाः शतं ययुः गृहीत्वा विविधानस्त्रान् प्रासान् खड्गान् परश्वधान् विसृजन्तो महाकाया मारुतिं पर्यवारयन्
ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः आजघ्नुर्वानरश्रेष्ठं बाणैश्चादित्यसन्निभैः आवर्तैव गङ्गायास्तो यस्य विपुलो महान् परिक्षिप्य हरिश्रेष्ठं सबभौ रक्षसां गणः ततो वातात्मजः क्रुद्धो भीमं रूपं समाश्रितः प्रासादस्य महान्तस्य स्तम्भं हेमपरिष्कृतम् उत्पाटयित्वा वेगेन हनुमान् पवनात्मजः ततस्तं भ्रामयामास शतधारं महाबलः तत्र चाग्निः समभवत् प्रासादश्चाप्यदह्यत दह्यमानं ततो दृष्ट्वा प्रासादं हरियूथपः स राक्षसशतं हत्वा वज्रेणेन्द्रैवासुरान् अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत् मादृशानां सहस्राणि विसृष्टानि महात्मनां बलिनां वानरेन्द्राणां सुग्रीववशवर्तिनाम् अटन्ति वसुधां कृत्स्नां वयमन्ये च वानराः दशनागबलाः केचित् दशगुणोत्तराः केचिन्नागसहस्रस्य बभूवुस्तुल्यविक्रमाः सन्ति चौघबलाः केचिद्वायुबलोपमाः अप्रमेयबलाश्चान्ये तत्रासन् हरियूथपाः ईदृग्विधैस्तु हरिभिर्वृतोदन्तनखायुधैः शतैः शतसहस्रैश्च कोटिभिरयुतैरपि आगमिष्यति सुग्रीवः सर्वेषां वो निषूदनः नेयमस्ति पुरी लङ्का न यूयं न च रावणः यस्मादिक्ष्वाकुनाथेन बद्धं वैरं महात्मना इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 43 सर्गः। अथ 44 सर्गः। संदिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंष्ट्रो निर्जगामधनुर्धरः रक्तमाल्याम्बरधरः स्रग्वीरुचिरकुण्डलः महान् विवृत्तनयनश्चण्डः समरदुर्जयः धनुश्चक्रधनुः प्रख्यं महद्रुचिरसायकम् विस्फारयानो वेगेन वज्राशनि समस्वनम् तस्य विस्फारघोषेण धनुषो महता दिशः प्रदिशश्च नभश्चैव सहसा समपूर्यत रथेन खरयुक्तेन तमागतमुदीक्ष्य सः हनुमान् वेगसम्पन्नो जहर्ष च ननाद च तं तोरणविटङ्कस्थं हनुमन्तं महाकपिं जम्बुमाली महाबाहुर्विव्याधनिशितैः शरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिना बाह्वोर्विव्याधनाराचैर्दशभिस्तं कपीश्वरम् तस्य तत्शुशुभेताम्रं शरेणाभिहतं मुखं शरदीवाम्बुजं फुल्लं विद्धं भास्कररश्मिना तत्तस्य रक्तं रक्तेन रञ्जितं शुशुभे मुखं यथाकाशे महापद्मं सिक्तं चन्दनबिन्दुभिः चुकोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वेति विपुलां ददर्श महतीं शिलां तरसा तां सपुत्पाट्य चिक्षेप बलवद्बली तां शरैर्दशभिः क्रुद्धस्ताडयामास राक्षसः विपन्नं कर्म तद्दृष्ट्वा हनुमांश्चण्डविक्रमः सालं विपुलमुत्पाट्य भ्रामयामास वीर्यवान् भ्रामयन्तं कपिं दृष्ट्वा सालवृक्षं महाबलं चिक्षेप सुबहून् बाणान् जम्बुमाली महाबलः सालं चतुर्भिश्चिच्छेद वानरं पञ्चभिर्भुजे पुरस्येकेन बाणेन दशभिस्तु स्तनान्तरे सशरैः पूरिततनुः क्रोधेन महतावृतः तमेव परिघं गृह्य भ्रामयामास वेगितः अतिवेगोतिवेगेन भ्रामयित्वा बलोत्कटः परिघं पातयामास जम्बुमालेर्महोरसी तस्य चैव शिरो नास्ति न बाहो न च जानुनी न धनुर्न रथो नाश्वास्तत्रादृश्यन्त नेषवः सहतः सहसा तेन जम्बुमाली महाबलः
पपात निहतो भूमौ चूर्णिताङ्गविभूषणः जम्बुमालिञ्च निहतं किङ्करांश्च महाबलान् चुक्रोध रावणः श्रुत्वा कोपसंरक्तलोचनः सरोषसंवर्तितताम्रलोचनः प्रहस्तपुत्रे निहते महाबले अमात्य पुत्रानतिवीर्यविक्रमान् समादिदेशाशु निशाचरेश्वरः इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 44 सर्गः। अथ 45 सर्गः। ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणः सुताः निर्ययुर्भवनात् तस्मात् सप्तार्चिवर्चसः महाबलपरीवारा धनुष्मन्तो महाबलाः कृतास्त्रास्त्रविदां श्रेष्ठाः परस्परजयैषिणः हेमजालपरिक्षिप्तैर्ध्वजवद्भिः पताकिभिः तोयदस्वननिर्घोषैर्वाजयुक्तैर्महारथैः तप्तकाञ्चनचित्राणि चापान्यमितविक्रमाः विस्फारयन्तः संहृष्टास्तटित्वन्तैवाम्बुदाः जनन्यस्तु ततस्तेषां विदित्वा किङ्करान् हतान् बभूवुः शोकसम्भ्रान्ताः सबान्धवसुहृज्जनाः ते परस्परसङ्घर्षात् तप्तकाञ्चनभूषणाः अभिपेतुर्हनूमन्तं तोरणस्थमवस्थितम् सृजन्तो बाणवृष्टिं ते रथगर्जितनिस्वनाः वृष्टिमन्त इवाम्भोदा विचेरुर्नैरृताम्बुदाः अवकीर्णस्ततस्ताभिर्हनुमान् शरवृष्टिभिः अभवत् संवृताकारः शैलराडिववृष्टिभिः सशरान् मोघयामास तेषामाशुचरः कपिः रथवेगञ्च वीराणां विचरन् विमलेऽम्बरे सतैः क्रीडन् धनुष्मद्भिर्व्योम्नि वीरः प्रकाशते धनुष्मद्भिर्यथा मेघैर्मारुतः प्रभुरम्बरे सकृत्वा निनदं घोरं त्रासयंस्तां महाचमूं चकार हनुमान् वेगं तेषु रक्षस्सु वीर्यवान् तलेनाभ्यहनत्कांश्चित् पादैः कांश्चित् परन्तपः मुष्टिनाभ्यहनत्कांश्चित् नखैः कांश्चित् व्यदारयत् प्रममाधोरसा कांश्चिदूरुभ्यामपरान् कपिः केचित् तस्य निनादेन तत्रैव पतिता भुवि ततस्तेष्ववसन्नेषु भूमौ निपतितेषु च तत्सैन्यमगमत्सर्वं दिशो दश भयार्दितम् विनेदुर्विस्वरं नागा निपेतुर्भुवि वाजिनः भग्ननीडध्वजच्छत्रैर्भूश्च कीर्णाभवद्रथैः स्रवतारुधिरेणाथ स्रवन्त्यो दर्शिताः पथि विविधैश्च स्वरैर्लङ्काननादविकृतं तदा सतान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्डपराक्रमः कपिः युयुत्सुरन्यैः पुनरेव राक्षसैस्तमेव वीरोऽभिजगामतोरणम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 45 सर्गः। अथ 45 सर्गः। अथ 46 सर्गः। हतान् मन्त्रिसुतान् बुद्ध्वा वानरेण महात्मना रावणः संवृताकारश्चकारमतिमुत्तमाम् स विरूपाक्षयूपाक्षौ दुर्धरं चैव राक्षसं प्रघसंभासकर्णं च पञ्चसेनाग्रनायकान् सन्दिदेशरसग्रीवो वीरान्नयविशारदान् हनुमद्ग्रहणव्यग्रान् वायुवेगसमान् युधि यातसेनाग्रगाः सर्वे महाबलपरिग्रहाः सवाजिरथमातङ्गाः सकपिश्यास्यतामिति यत्नैश्च खलु भाव्यं स्यात्तमासाद्यवनालयं कर्म चापि समाधेयं देशकालविरोधिनं न ह्यहं तं कपिं मन्ये कर्मणा प्रतितर्कयन् सर्वथा तन्महद्भूतं महाबलपरिग्रहं भवेदिन्द्रेण वा सृष्टमस्मदर्थं तपोबलात् सनागयक्षगन्धर्वा देवासुरमहर्षयः युष्माभिः सहितैः सर्वैर्मया सह विनिर्जिताः
तैरवश्यं विधातव्यं जलीकं किञ्चिदेव नः तदेव नात्र सन्देहः प्रसह्य परिगृह्यताम् नावमान्यो भवद्भिश्च हरिर्धीरपराक्रमः दृष्टा हि हरयः पूर्वं मया विपुलविक्रमाः वाली च सह सुग्रीवो जाम्बवांश्च महाबलः नीलः सेनापतिश्चैव ये चान्ये द्विविदादयः नैवं तेषां गतिर्भीमा न तेजो न पराक्रमः न मतिर्न बलोत्साहौ न रूपपरिकल्पनम् महत्सत्त्वमिदं ज्ञेयं कपिरूपं व्यवस्थितं प्रयत्नं महदास्थाय क्रियतामस्य निग्रहः कामं लोकास्त्रयस्येन्द्राः ससुरासुरमानवाः भवतामग्रतस्थातुं न पर्याप्तारणाजिरे तथापि तु न यज्ञेन जयमाकाङ्क्षतारणे आत्मारक्ष्यः प्रयत्नेन युद्धसिद्धिर्हि चञ्चला ते स्वामि वचनं सर्वे प्रतिगृह्य महौजसः समुत्पेतुर्महावेगा हुतास्य समतेजसः रथैर्मत्तैश्च मातङ्गैर्वाजिभिश्च महाजवैः शस्त्रैश्च विविधैस्तीक्ष्णैः सर्वैश्चोपचिताबलैः ततस्तं ददृशुर्वीरा दीप्यमानं महाकपिं रश्मिमन्तमिवोद्यन्तं स्वतेजो रश्मिमालिनं तोरणस्थं महोत्साहं महासत्त्वं महाबलं महामतिं महावेगं महाकायं महाबलं तं समीक्ष्यैव ते सर्वे दिक्षु सर्वास्वस्थिताः तैस्तैः प्रहरणैर्भीमैरभिपेतुस्ततस्ततः तस्य पञ्चायसास्तीक्ष्णाश्चिताः पीतमुखाः शराः शिरस्युत्पलपत्राभा दुर्धरेण निपातिताः सतैः पञ्चभिराविद्धः शरैः शिरसि वानरः उत्पपातनदन्व्योम्नि दिशो दश विनादयन् ततस्तु दुर्धरो वीरः सरथः सज्जकार्मुकः किरन् शरशतैस्तीक्ष्णैरभिपेदे महाबलः सकपिर्वारयामास तं व्योम्नि शरवर्षिणं वृष्टिमन्तं पयोदान्ते पयोदमिव मारुतः अर्द्यमानस्ततस्तेन दुर्धरेणानिलात्मजः चकार कदनं भूयो व्यवर्धत च वेगवान् सदूरं सहसोत्पत्य दुर्धरस्य रथे हरिः निपपात महावेगो विद्युद्राशिर्गिराविव ततः समथिताष्टाश्वं रथं भग्नाक्षकूबरं विहायन्यपतद्भूमौ दुर्धरस्त्यक्तजीवितः तं विरूपाक्षयूपाक्षौ दृष्ट्वा निपतितं भुवि सञ्जातरोषौ दुर्धर्षा उत्पेतदुररिन्दमौ सताभ्यां सहसोत्पत्य विष्ठितो विमलेऽम्बरे मुद्गराभ्यां महाबाहुर्वक्षस्य विहतः कपिः तयोर्वेगवतोर्वेगं विनिहत्य महाबलः निपपात पुनर्भूमौ सुपर्णसमविक्रमः ससालवृक्षमासाद्य तमुत्पाट्य च वानरः ताउभौ राक्षसौ वीरौ जगान पवनात्मजः ततस्तां स्त्रीन् हतान् ज्ञात्वा वानरेण तरस्विना अभिपेदे महावेगः प्रसह्य प्रकसो हरिं भासकर्णश्च संक्रुद्धः शूलमादाय वीर्यवान् एकतः कपिशार्दूलं यशस्विनमवस्थितं पट्टसेन शिताग्रेण प्रघसः प्रत्ययोधयत् भासकर्णश्च शूलेन राक्षसः कपिसत्तमम् सताभ्यां विक्षतैर्गात्रैरसृग्दिग्धतनोरुहः अभवद्वानरः क्रुद्धो बालसूर्यसमप्रभः समुत्पाट्य गिरेः शृङ्गं समृगव्याळपादपं जघान हनुमान् वीरो राक्षसौ कपिकुञ्जरः ततस्तेष्ववसन्नेषु सेनापतिषु पञ्चसु बलं तदवशेषं च नाशयामास वानरः अश्वैरश्वान् गजैर्नागान् योधैर्योधान् रथैरथान् सकपिर्नाशयामास सहस्राक्षैवासुरान् हतैर्नागैश्च तुरगैर्भग्नाक्षैश्च महारथैः हतैश्च राक्षसैर्भूमिरुद्धमार्गासमन्ततः ततः कपिस्तान् ध्वजिनीपतीन् रणे निहत्य वीरान् सबलान् सवाहनान्
समीक्ष्य वीरः परिगृह्य तोरणं कृतक्षणः काल इव प्रजाक्षये। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 46 सर्गः। अथ 46 अथ 47 सर्गः। सेनापतीन् पञ्चशतु प्रमापितान् हनूमता सानुचरान् सवाहनान् समीक्ष्य राजा समरोद्धतोन्मुखं कुमारमक्षं प्रसमैक्षताग्रतः। स तस्य दृष्ट्यर्पणसम्प्रचोदितः प्रतापवान् काञ्चन चित्रकार्मुकः समुत्पपाताध सदस्युदीरितो द्विजातिमुख्यैर्हविषेव पावकः। ततो महद्बालदिवाकरप्रभं प्रतप्तजाम्बूनदजालसन्ततं रथं समास्थाय ययौ सवीर्यवान् महाहरिं तं प्रति नैरृतऋषभः। ततस्तपःसङ्ग्रहसञ्चयार्जितं प्रतप्तजाम्बूनदजालशोभितं पताकिनं रत्नविभूषितध्वजं मनोजवाष्टाश्ववरैः सुयोजितं सुरासुराधृश्यमसङ्गचारिणं रविप्रभं व्योमचरं समाहितं सतूणमष्टासि निबद्धबन्धुरं यथाक्रमावेशितशक्तितोमरं विराजमानं प्रतिपूर्णवस्तुना सहेमदाम्ना शिशिसूर्यवर्चसा। दिवाकराभं रथमास्थितस्ततः स निर्जगामामरतुल्यविक्रमः सपूरयन् खञ्चमहीं च साचलां तुरङ्गमातङ्गमहारथस्वनैः बलैः समेतैः सहितोरणस्थितं समर्थमासीनमुपागमत्कविम् सतं समासाद्य हरिं हरीक्षणो युगान्तकालाग्निमिव प्रजाक्षये। अवस्थितं विस्मितजातसम्भ्रमः समैक्षताक्षो बहुमानचक्षुषा स तस्य वेगं च कपेर्महात्मनः पराक्रमं चारिषु पार्थिवात्मजः विचारयन् स्वं च बलं महाबलो हिमक्षये सूर्य इवाभिवर्धते। स जातमन्युः प्रसमीक्ष्य विक्रमं स्थिरं स्थितः संयति दुर्निवारणम् समाहितात्मा हनुमन्तमाहवे प्रचोदयामास शरैस्त्रिभिश्चितैः। ततः कपिं तं प्रसमीक्ष्य गर्वितं जितश्रमं शत्रुपराजयोर्जितम् अवैक्षताक्षः समुदीर्णमानसः स बाणपाणिः प्रगृहीतकार्मुकः स हेमनिष्काङ्गदचारुकुण्डलः समाससादाशु पराक्रमः कपिम् तयोर्बभूव प्रतिमः समागमः सुरासुराणामपि सम्भ्रमप्रदः ररास भूमिर्न ततापभानुमान् ववौ न वायुः प्रचचालचाचलः कपेः कुमारस्य च वीक्ष्य संयुगं ननाद च द्यौरुदधिश्च चुक्षुभे। ततः स वीरः सुमुखान् पतत्रिणः सुवर्णपुङ्खान् सविशानिवोरगान् समाधि संयोग विमोक्षतत्त्ववित्सरानधत्रीन् कपिमूर्ध्न्यपातयत् सतैः शरैर्मूर्ध्नि समं निपातितैः क्षरन्नसृग्दिग्धविवृत्तलोचनः नवोदितादित्यनिभः शरांशुमान् व्यराजतादित्यैवांशुमालिकः। ततः स पिङ्गाधिपमन्त्रिसत्तमः समीक्ष्य तं राजवरात्मजं रणे उदग्रचित्रायुधचित्रकार्मुकं जहर्ष चापूर्यत चाहवोन्मुखः समन्दराग्रस्थैवांशुमालिको विवृद्धकोपो बलवीर्यसंयुतः कुमारमक्षं सबलं सवाहनं ददाह नेत्राग्निमरीचिभिस्तदा। ततः स बाणासनचित्रकार्मुकः शरप्रवर्षो युधिराक्षसाम्बुदः शरान्मुमोचाशु हरीश्वराचरे वलाहकोष्टिमिवाचलोत्तमे। ततः कपिस्तं रणचण्डविक्रमं विवृद्धतेजो बलवीर्यसंयुतं
कुमारमक्षं प्रसमीक्ष्य संयुगेन नादहर्षाद्घनतुल्यविक्रमः स बालभावाद्युधिवीर्यदर्पितः प्रवृद्धमन्युः क्षतजोपमेक्षणः समाससादाप्रतिमं कपिं रणे गजो महाकोपमिवावृतं तृणैः स तेन बाणैः प्रसभं निपातितैश्चकारनादङ्घननादनिस्वनः समुत्पपाताशु नभः समारुतिर्भुजोर्विक्षेपणघोरदर्शनः समुत्पतं तं समभिद्रवद्बली स राक्षसानां प्रवरः प्रतापवान् रथिश्रेष्ठतमः किरंशरैः पयोधरश्चैरमिवाश्मवृष्टिभिः सतान् शरांस्तस्य हरिर्विमोक्षयन् चचारवीरः पथिवायुसेविते शरान्तरे मारुतवद्विनिष्पतन्मनोजवः संयति चण्डविक्रमः तमात्तबाणासनमाहवोन्मुखं खमास्तृणं तं विशिखैश्चरोत्तमैः अवैक्षताक्षं बहुमानचक्षुषा जगामचिन्तां च समारुतात्मजः ततः शरैर्भिन्नभुजान्तरः कपिः कुमारवीरेण महात्मना नदन् महाभुजः कर्मविशेषतत्त्वविद्विचिन्तयामासरणे पराक्रमम् अबालवद्बालदिवाकरप्रभः करोत्ययं कर्म महन्महाबलः न चास्य सर्वाहवकर्मशोभिनः प्रमापणे मे मतिरत्र जायते अयं महात्मा च महांश्च वीर्यतः समाहितश्चातिसहश्च संयुगे असंशयं कर्मगुणोदयादयं सनागयक्षैर्मुनिभिश्च पूजितः पराक्रमोत्साहविवृद्धमानसः समीक्षते मां प्रमुखागतस्थितः पराक्रमो ह्यस्य मनांसि कम्पयेत् सुरासुराणामपि शीघ्रगामिनः न खल्वयं नाभिभवेदुपेक्षितः पराक्रमो ह्यस्य रणे विवर्धते प्रमापणं त्वेव ममास्य रोचते न वर्धमानोऽग्निरुपेक्षितुं क्षमः इति प्रवेगन्तु परस्य तर्कयन् स्वकर्मयोगं च विधाय वीर्यवान् चकार वेगन्तु महाबलस्तदा मतिं च चक्रेस्य वधे महाकपिः सतस्य तानष्टः यान् महाजवान् समाहितान् भारसहान् विवर्तने जघानवीरः पथिवायुसेविते तलप्रहारैः पवनात्मजः कपिः ततस्तलेनाभिहतो महारथः सतस्य पिङ्गाधिपमन्त्रिनिर्जितः प्रभग्ननीडः परिमुक्तकूबरः पपात भूमौ हतवाजिरम्बरात् सतं परित्यज्य महारथो रथं सकार्मुकः खड्गधरः कमुत्पतन् तपोभियोगादृशिरुग्रवीर्यवान् विहाय देहं मरुतामिवालयम् ततः कपिस्तं विचरन्तमम्बरे पतत्रिराजानिलसिद्धसेविते समेत्य तं मारुततुल्यविक्रमः क्रमेण जग्राहसपादयोर्दृढम् सतं समाविध्य सहस्रशः कपिर्महोरगं गृह्य इवाण्डजेश्वरः मुमोच वेगात् पितृतुल्यविक्रमो महीतले संयति वानरोत्तमः स भग्नबाहूरुकटीशिरोधरः क्षरन्नसृङ्निर्मथितास्थिलोचनः स भग्नसन्धिः प्रविकीर्णबन्धनो हतः क्षितौ वायुसुतेन राक्षसः महाकपिर्भूमितले निपीड्यतं चकार रक्षोऽधिपतेर्महद्भयम् महर्षिभिश्चक्रचरैर्महाव्रतैः समेत्य भूतैश्च स यक्षपन्नगैः सुरैश्च सेन्द्रैर्भृशजातविस्मयैर्हते कुमारे स कपिर्निरीक्षितः निहत्य तं वज्रिसुतोपमप्रभं कुमारमक्षं क्षतजोपमेक्षणम् तमेव वीरोऽभिजगामतोरणं कृतक्षणः कालैव प्रजाक्षये इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 47 सर्गः।
स्वस्ति प्रजात परिपालयन्तां न्यायेन मार्गेण महीमहिंसा गोब्राह्मणेभ्यो शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्यन्ति पृथिवी च तालिनी तेषोऽयं शोभरहितो ब्राह्मणाः सन्तु निर्भयाः लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय येषाम् इन्दिवरश्यामो हृदयस्थो जनार्दनः रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पते नमः मंगलम कौसलेन्द्राय महनीय गुणाब्दे चक्रवर्ती तनूजाय सर्वभौमाय मंगलम कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा निष्कृतो स्वभावात् करोमि यत्तत् सकलं परस्मै नारायणायेति समर्पयामि।